शरश्चोपासते दया माम अद्य मे दयाग्ने मेधाविनं कुरु गुरु ब्रह्मा गुरु विष्णु गुरुरेव महेश्वर गुरु साक्षात् परम ब्रह्म तस्मै श्री गुरवे नमः। नीलाचल निवासाय नित्याय परमात्मने बलभद्र सुभद्राभ्यां जगन्नाथाय ते नमः। सदाशिव समारंभां शंकराचार्य मध्यमां अस्मदाचार्य पर्यंतं वंदे गुरु परंपरा मन्यः कृपाण पाणि सिखाः सद सरस्वती भंडागारस्य दक्षिणे पूषणे च तत्तचित्ताः भारतस्य लब्ध प्रतिष्ठा विद्वांसः अस्माकं सौभाग्यात् भगवत्याः शारदाम्बिकायाश्च आशीर्वादात् व्यासस्त्री परिवारस्य शैक्षणिकी यात्रा इदानीं जापतव्यं अस्ति। बहूनां शास्त्राणां चर्चा बहूनां विषयाणां चर्चा जाता इदानीं मुख्यदायकं शास्त्रम् आधारीकृत्य अस्माभिः चर्चा क्रियते। ये अनुभविनः विद्वांसः सन्ति तेषां मुखारविन्दात् गते रविवासरे अस्माभिः कृतं दारुब्रह्मस्य जगन्नाथ महामहोपाध्याय आचार्य हरिकृष्ण सत्पति महोदयः तेषाम् अनुभवेन सह यत् शास्त्रीयं वचनमस्ति तेषां सर्वेषां शास्त्रीयवचनानां प्रस्थापनं तैः कृतम्। अद्य तु काचित् आह्लादिनी शक्ति वर्तते यां शक्तिम् आधारीकृत्य सम्पूर्णं विश्वं प्रचलति तां शक्तिं पूरीकृत्य अद्य अस्माकं व्याख्यानमस्ति। ये वस्तुतः शक्तितत्त्वस्य प्रकृष्टवेतारः सन्ति आचार्य हरिकृष्ण महापात्र महोदयाः सदाशिव परिसरस्य प्राक्तनः प्राचार्यः निर्देशकाः विशेषतः वैष्णव दर्शने कलस्पर्शन विद्वांसः तेषां मुखारविन्दात् अद्य वयं श्रोष्यामः श्रीराधा तत्व विमर्श इति विषये। अद्य अस्माभिः सह संयुक्ताः सन्ति भारतस्य लब्ध प्रतिष्ठाः विद्वांसः आचार्य हरिकृष्ण सत्पति महोदयाः ये तु अस्माकं तु कल्पवटतुल्याः सन्ति तेषाम् आचार्याणां छायायाम् स्थित्वा व्यासशास्त्री परिवार कार्यक्रमं परिचालयति। अन्येपि च शास्त्रीयवृक्षस्य वर्धनार्थम् अस्माभिः सह सर्वदा वर्तन्ते अस्माकं परमप्रियाः गुरवः कवयः युगाचार्यः शास्त्रपुराणेषु दत्तचित्ताः आचार्याः प्रमोदचन्द्रवर्याः आचार्य हरिकृष्ण महापात्र महोदयानां विषये किमपि वक्तव्यं नास्ति। संस्कृतपरिवारे एतादृशः जनः नास्ति एतावत् आचार्याणां सौहार्द्यं कदाचित् न अनुभूतवती। अतः तेषाम् आचार्याणाम् उपस्थितिः एव राधा तत्त्वस्य परिप्रकाशनस्य सन्देहस्य आनन्दस्य विषयः अस्माकं कार्यक्रमस्य संयोजनार्थं तिरुपतीयः आचार्याः अस्माकं प्रियतमः भ्रातरः सोमनाथ दासवर्याः अस्माभिः सन्तुष्टाः सन्ति एतावत् सन्तुष्टं करिष्यन्ति। भगवतः कृपया अद्य अस्माकं यात्रा भवति महाकाले परं प्रति अतः सम्पूर्ण कार्यक्रमस्य संयोजनम् एव करिष्यति अस्माकं भ्रातरः सोमनाथ दासवर्याः। इदानीं कार्यक्रमस्य प्रारम्भाय अहम् अनुमन्ते यत् अस्माकं दुर्गाचरणसत्महोदय तिरुपत्या सति वैदिकमङ्गलाचरणम् उपस्थापयति तदनन्तरमेव आचार्य सोमनाथ दासवर्या कार्यक्रमस्य संयोजनं करिष्यन्ति। श्री गुरुभ्यो नमः हरिः ओम्। यस्तु सर्वाणि भूतान्यात्मन्नेवानुपश्यति सर्वभूतेषु चात्मानं ततो न विजुगुप्सते यस्मिन् सर्वाणि भूतान्यात्मैवाभूद्विजानतः तत्र को
कविर्मा विष्णु हरि ओ सोनाथ वर्या हरिः ओम् कालिन्द्यः पुलिनेषु केलिकुपितान् उत्सृज्य रासे रसं गच्छन्तीम् अनुगच्छताश्रु कलुषां कंसद्विशोराधिकां तत्पादप्रतिमा निवेशितपदस्योद्भूतरोमोद्गतेः अक्षुन्नोनुनयं प्रसन्न दयिता दृष्टस्य कृष्णातु वः अक्षुन्नोनुनयं प्रसन्न दयिता दृष्टस्य पुष्णातु वः सर्वेभ्यः गुरुभ्यः अहं प्रणततिं विनिवेदयामि महदिदं प्रमोदस्थानं यत् व्यासश्रीपरिवारपक्षतः क्रमबद्धतया सम्मेलनानि अन्तर्जालपटले आयोज्यन्ते अत्र विशिष्टाः विद्वांसः समागत्य अस्मान् प्रबोधयन्ति अस्माकं कृते ज्ञानयज्ञेऽस्मिन् तत्र ऋत्विकरूपेण यज्ञस्य साफल्यं साधयन्ति क्रमेऽस्मिन् अद्य अस्माभिः सह उपस्थिताः सन्ति आचार्याः हरे कृष्ण महापात्र महाभागाः भागवतपुरुषाः विद्वद्वरेण्याः वैयाकरणाः विष्णुभक्ताः वृन्दावनरसैकचित्ताः तेषां मुखकमलात् वयं राधातत्त्वम् आधारीकृत्य विशिष्टं व्याख्यानं श्रोष्यामः ततः पूर्वं तत्र पूज्यपूजायाः क्रमेऽस्मिन् समागतानां सर्वेषामपि अतिथीनां कृते स्वागतं विधातुम् आचार्याः प्रमोदचन्द्रमिश्रमहाभागाः गुरुगुरवः निवेद्यन्ते चतुर्मुखमुखं भोजवनहंसवधुर्मम मानसे राजतं नित्यं सर्वशुक्ला सरस्वती महतः आनन्दस्य विषयः यत् प्रतिरविवासरं व्यासश्रीपरिवारपक्षतः अपूर्वः कश्चित् कार्यक्रमः धारावाहिकतया विधीयते सर्वेषु कार्यक्रमेषु नवीनाः विषयाः संयुक्ताः भवन्ति तत्र जेषु च विषयेषु सर्वेषां बहुशङ्काः सन्ति यत्र समाधानं दुष्करं भवति तादृशाः विषयाः अत्र आयान्ति अतः समग्रभारतवर्षस्य सर्वे विद्वांसः उत्कण्ठिताः सन्तः एवं भूते पवित्रे कार्यक्रमे संयुक्ताः भवन्ति इतः पूर्वं गतरविवासरे आलोचनीयः विषयः आसीत् दारुब्रह्म श्रीजगन्नाथः भगवतः जगन्नाथस्य विषये आदिमूलादिकम् अन्त्यादिकं च किमपि न प्राप्नुवन्ति जनाः तादृशस्य गभीरतमविषयस्य आलोचनां श्रुत्वा वयं सर्वे विस्मिताः अभवाम गत रविवासरे अद्य तथा तादृशः कश्चित् कार्यक्रमः यत्र श्रीराधातत्त्वविमर्शः विषयः अस्ति केयं राधा यस्याः राधायाः विषये वयं यदि पश्यामः तदा अस्माकं प्राचीनतमग्रन्थे ऋग्वेदे राधाशब्दस्य व्यवहारः वर्तते परन्तु तत्र अनुराधा नक्षत्रार्थे तत्र श्रीमद्भागवते श्रीकृष्णस्य यथा चरितं वर्णितम् अस्ति न तथा श्रीराधायाः अतः रहस्यमयोऽयं विषयः
एवं भूतस्य विषयस्य मध्य पर्यालोचनां कर्तुं ये समागच्छन्ति। अतः अपूर्वेस्मिन् कार्यक्रमे सर्वेषां महान् आग्रहः परिदृश्यते। किं तत्राधातत्वं यस्य विचारः महाभारतेपि नास्ति, तथापि तादृशस्य गभीरतमस्य विषयस्य विचारः अद्य भविष्यति। ततः पूर्वं वयं पश्यामः अस्माकं अध्यक्षवर्याः अस्माभिः सह सन्ति, ये गत रविवासरे श्रीजगन्नाथतत्त्वम् उपस्थाप्य सर्वेषां हृदयकन्दरे परमानन्दं समुत्पादितवन्तः, सर्वेषां कार्यक्रमाणां दिग्दर्शकाः, अस्माकं सर्वेषां प्रोत्साहकाः, उत्साहदातारः, विश्वप्रसिद्धाः संस्कृतवाग्मिनः। अतः तेषां वयं आदौ स्वागतं कुर्मः। सादरं स्वागतं कुर्वे ध्यक्षाणां लसतां सतां विश्वविख्यात विदुषां श्रीहरे कृष्ण धीमतां एवं भूतानां आचार्य प्रवराणां अनेकेषां विश्वविद्यालयानां कुलपतिचराणां अपूर्व वाग्मिता संपन्नानां विदुषां अध्यक्षतां प्राप्य वयं धन्याः। पुनश्च अत्र ये संयोजनां कुर्वन्ति, समन्वयकरूपेण ये विराजन्ते, ते सर्वे सर्वदा कार्यतत्पराः। संयोजकानां सुधियां समन्वयकधीमतां स्वागतं स्वागतं तेषां ये सदस्यत्र संगता, अत्र ये ऑनलाइन माध्यमेन संगताः सन्ति तेषां सर्वेषां वयं स्वागतं सुस्वागतं व्याहरामः। प्रतिक्षणं पश्यामः श्रोतारः वर्धन्ते, सर्वेषां स्वागतं कुर्मः। पुनश्च अस्य गंभीरतमस्य तत्त्वस्य उपस्थापयितुं अद्य अस्माभिः सह ये सन्ति ते भवन्ति विद्वत्प्रवराः, शब्दशास्त्रविशारदाः, परमवैष्णवाः, येषां कण्ठतः वयं साक्षात् श्रोष्यामः एवं भूतं गभीरं तत्त्वं गभीरं रहस्यं, यतः विचारसमुद्रस्य कृते राधातत्त्वविचारक्रमे जे सागरे जे मन्दरायमाणाः सन्ति, यतः यावत्कालपर्यन्तं मन्दरपर्वतस्य उपस्थितिः न जायते तावत्कालपर्यन्तं समुद्रस्य यथा आलोडनं न जातं, रत्नानामपि उद्भवनं न जातं, तत्सर्वम् अस्माभिः प्राप्तम्। अतः केवलं मन्दराद्रिकरुणया यत् वयं पश्यामः रामायणकालतः समुद्रस्य लङ्घनं कृतवन्तः वानराः, परन्तु तेषां लङ्घनेन अस्माकं कोऽपि लाभः न जातः, किन्तु तद्विषये वर्तते एका मधुरा सूक्तिः, अब्धिर्लङ्घित एव वानरभटैः किं त्वस्य गम्भीरतः, मापातालनिमग्नपीवरतनु जानाति मन्थाचलः, मन्दरपर्वतः एव जानाति समुद्रस्य गम्भीरता गभीरता च कीदृशी, न तु एते वानराः। तथा वयं केवलं शास्त्राणि पश्यामः, परन्तु तेषां रहस्यं न जानीमः। ये तत्तत्त्वं जानन्ति राधातत्त्वं, तेषां वयं आदौ स्वागतं कुर्मः। राधातत्त्वविचारसागरविधौ जे मन्दराद्रूपमः जे पत्रेषु महत्तमः, नाम महापात्रमहोदयः, सुभरे कृष्णाभिधानाविधाबुधः श्रीमन्त हरे कृष्ण महापात्रमहोदयः, श्रीमद्भागवते महामुनिकृते
जेसांग मनीषानि सम सानंदं रमते रतिं वितनुते तेसांग मुदा स्वागतम् तेसां वयं स्वागतम् सुस्वागतम् व्यावराम जेसांग मनीषा सर्वदा अस्मिन् तत्त्वे रमते रतिं च प्रतनुते एवं भूतानां वैष्णवोत्तमानां आचार्य प्रवराणां वयं स्वागतम् सुस्वागतम् व्यावराम राधा तत्व विचार सागर विधौ जे मंदराद्रि उपमा जे पत्रेषु महत्तमा सुवहरे कृष्णा विधाना बुधा श्रीमद् भागवते महामुनि कृते जे सांग मनीषा निसं सानंदं रमते रतिं च तनुते ते सांग मुदा स्वागतम् अद्य कृष्णद्वयी वयं पश्यामः अस्माकं अध्यक्षवर्ज्याः हरे कृष्ण सत्पथी महोदयः तथा अद्य आधार पुरुषः हरे कृष्ण महापात्र महोदयः राधा तत्त्वस्य गभीरं पर्यालोचनं कर्तुं एवं भूतानां विद्वद्वराणां वयं स्वागतं सुस्वागतं व्याहराम यस्य आद्यन्तं न प्राप्नुयाम जयतु भारतं जय धन्यवादाः आचार्याः भवन्तः सर्वदा एव अस्माकं परिवारस्य मुख्यरूपेण समागतानाम् अतिथीनां स्वागतं कुर्वन्ति प्रति कार्यक्रमं भवताम् उपस्थितिः एव अस्माकं कार्यक्रमम् अग्रे नयति वयं सर्वे धन्यः भवद् वचनोक्तरीत्या वयं जानीमः यत् श्रीमद्भागवते राधातत्त्वं कुत्रापि वर्णितं नास्ति परन्तु तत्र एकः श्लोकः वर्तते दशमस्कन्धे त्रिंशत्तमे अध्याये अष्टाविंशतितमः श्लोकः अनया राधितो नूनं भगवान् हरिरीश्वरः यन्नो विहाय गोविन्दः प्रीतो याम् अनयत् रहः इति अयं श्लोकः अस्ति अत्र अनया राधितः इति पदेन राधाशब्दस्य सूचना लभ्यते केचन टीकाकाराः अनयाराधितः इति पृथक् प्रयोगेण राधितः इति इतच् प्रत्ययेन पदं सम्भावयन्ति अनया गोप्याः हरिः राधितः सञ्जातराधः इति राधा विशिष्टो जातः इति व्याख्यान्ति यथा पुष्पेण पुष्पितः इति तथैव राधया राधितः इति व्याख्यानेन अत्र रहस्यं भवति यत् यदा व्यासदेवः सुखदेवः परीक्षितं प्रति भागवतं श्रावितवान् तदा राधा शब्दोच्चारणेन मूर्छितः जातः तथा शक्तिः राधा तत्त्वे वर्तते लादिनी शक्तिः तथा वर्तते तदर्थम् एव सप्तदिनेषु तत्र भागवतस्य कथनं स्याद् इति विचिन्त्य तत्र राधा शब्दम् ऊह्यं कृत्वा तत्र राधा शब्दस्य उल्लेखनं विना सम्पूर्णं भागवतं सः श्रावितवान् येन सप्तसु दिनेषु भागवत तत्त्वं पूर्णं कर्तुं समर्थः स्यात् एवं प्रकारेण अस्ति तत्र अस्माकं ये भागवतपुरुषाः अस्मिन् सन्दर्भे वदिष्यन्ति राधातत्त्वम् आधारीकृत्य राधा तु लादिनी शक्तिः वर्तते तत्र स्वरूपशक्तिः भगवतः त्रिषु शक्ति तिसृषु शक्तिषु राधाशक्तिः लादिनी शक्तिः अस्ति अतः अस्य तत्त्वस्य विषये उल्लेखनं क्रियते ततः पूर्वम् अस्माकं ये मार्गदर्शकाः भवन्ति अस्माकं गुरवः भवन्ति आचार्याः शतपति महोदयाः ते अस्मिन् सन्दर्भे अस्मान् प्रारम्भिक वचांसि उक्त्वा सनाथयन्तु इति निवेदयामि धन्यवादाः नमस्काराः सर्वेभ्यः नमो नमः अस्माकं परमं सौभाग्यं यत् व्यासश्रीपरिवारपक्षतः ये ये कार्यक्रमाः अस्माभिः आयोज्यन्ते तेषां कार्यक्रमाणां महत्त्वपूर्णं लक्ष्यं भवति यथा अस्माकं कर्णधारेण बुद्धेश्वरेण उक्तं यत् धर्मार्थकाममोक्षाणाम् इति चतुर्णां वर्गाणां कथम् अनायासेन प्राप्तिः भविष्यति शास्त्रार्थतत्त्वमाध्यमेन अतः उक्तं धर्मार्थकाममोक्षेषु वैचखण्यं कलासु च करोति कीर्तिं प्रीतिं च साधुकाव्यनिषेवनं साधुशास्त्रनिषेवनं
यदि सत्शास्त्राणाम् आलोचनं भवति तर्हि अस्माकं धर्म प्राप्तिः भवति, अर्थ प्राप्तिः भवति। काम नाम धर्मानुमोदित काम, अर्थः नाम धर्मानुमोदित अर्थः। नो चेत् शंकराचार्येण उक्तम् अर्थम् अनर्थम् भावय नित्यम्। नो चेत् काम विषये तु त्रिविधम् नरकस्येदम् द्वारम् नाशनमात्मन काम एष क्रोध एष लोभः इति स कामः न भवति। धर्मार्थ धर्मानुमोदित कामः शास्त्राणाम् समालोचनेन पर्यालोचनेन अस्माभिः प्राप्यते। सम्प्रति मोक्ष प्राप्त्यर्थम् बुद्धेश्वरेण उक्तम् काव्यशास्त्राणाम् आलोचनम्, वेदशास्त्राणाम् आलोचनम्, सम्प्रति आध्यात्मिकशास्त्राणाम् तत्त्वानाम् आलोचनम् अस्माभिः क्रियते। येन ये संस्कृतं पठयन्ति, ये पाठयन्ति, ये संस्कृतविषये अनुसन्धानं कुर्वन्ति, ये संस्कृतानुरागिणः, सर्वे यथा सम्पूर्णमानवाः भविष्यन्ति। सर्वेषाम् अन्तःकरणस्थितायाः दिव्यचेतनायाः जागरणं भविष्यति। तदर्थम् अस्माभिः अयं विनम्रप्रयासः क्रियते। अभूतपूर्वः अयं प्रयासः, असाधारणः अयं प्रयासः। भवन्तः सर्वे धन्यधन्याः सुहृद्वराः, ये व्यासश्रीपरिवारेण सह सम्पृक्ताः। नास्ति बुद्धिरजुगुतस्य न चाजुगुतस्य भावना। अहं तु कथयामि, ये व्यासश्रीपरिवारेण सार्धं सम्पृक्ताः संयुक्ताः न भवन्ति ते अजुगुताः, ते विजुगुताः। औ नास्ति बुद्धिरजुगुतस्य, अजुगतानां बुद्धिर्नास्ति। शास्त्रप्रसङ्गे तादृशी बुद्धिर्भवतां न भविष्यति। यथा ये अत्र योगदानं कृत्वा युक्ताः सन्तः एव स्वकीयां बुद्धिं प्रकटयन्ति। अतः वयं सर्वे धन्यधन्याः, भवन्तः धन्यधन्याः। शताधिकाः सहस्राधिकाः अनुसन्धातारः विद्यार्थिनः विद्यार्थिन्यः शिक्षकाः अध्यापकाः गुरवः संयुक्ताः भवन्ति। न चाजुक्तस्य भावना। परिवारात् विजुक्ताः वयं यदि भवामः अस्माकं भावना न भविष्यति। केवलम् अन्तःकरणम् अस्माकं दुर्भावनाद्वारा परिपूर्णं भविष्यति। नास्ति बुद्धिरजुक्तस्य न चाजुक्तस्य भावना, न चाभावयतः शान्ति। शान्ति सुभावनायुक्तस्य जनस्य शान्तिः कुतः, अशान्तस्य कुतः सुखम्, सुखं कथम् आगमिष्यति। अतः अस्माकम् आध्यात्मिकं शास्त्रं ज्ञानं तु भवति अध्यात्मज्ञाननित्यत्वं तत्त्वज्ञानार्थदर्शनम् एतत् ज्ञानमिति प्रोक्तम्। अज्ञानं जततोऽन्यथा अध्यात्मतत्त्वसम्पन्नं ज्ञानं वस्तुतः ज्ञानम्। औ तच्चादृशं ज्ञानं न हि ज्ञानेन सदृशं पवित्रमिह विद्यते, तत्स्वयं योगसंसिद्धे कालेन आत्मनि विन्दति। योगसंसिद्धः मनुष्यः कालेन आत्मनि विन्दति, दट् इस् काल्ड् नेचुरल् लर्निङ्ग्। त्रिविधं लर्निङ्ग् विद्यते, ज्ञानं त्रिविधं, फार्मल् लर्निङ्ग्, इन्फार्मल् लर्निङ्ग्, नेचुरल् लर्निङ्ग्। फार्मल् लर्निङ्ग् तु अस्माकं शिक्षानुष्ठानेषु प्राप्यते, इन्फार्मल् लर्निङ्ग् कम्युनिटी एजुकेशन् सेंटर इत्यादिकं करेस्पोंडेंस कोर्स इत्यादि द्वारा प्राप्यते। नेचुरल लर्निंग तत्तु अद्भुतं ज्ञानं, तत्स्वयं योग संसिद्धि कालेन आत्मनि विन्दते। कालिदासः कुत्र पीएचडी उपाधिं प्राप्तवन्तः, ते का प्राप्तवान्? भीमभोई कुत्र विश्वविद्यालयं प्रति गतवान्? नहि, औपचारिकी शिक्षा नासीत्, पुनः अनौपचारिकी शिक्षा अपि नासीत्। तथापि एका शिक्षा आसीत् जातु स्वाभाविकी शिक्षा, तत्त्वयं योग संचित। काचन शक्ति अस्माकम् अभ्यन्तरे विद्यते, या शक्तिः सर्वदा अस्मान् प्रोत प्रचोदयति। अस्मभ्यं सर्वा सम्पदः एव प्रददाति सा शक्तिः। सा सकृत् शक्तिः तदा धीरं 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 जागृता भवति, तदा योगसंसिद्धः कालेनात्मनि विन्दति। योगशास्त्रानुसारेण मूलाधारचक्रस्थिता सा शक्तिः यदा स्वाधिष्ठानचक्रम्, अनाहातचक्रम्, विशुद्धचक्रम्, आज्ञाचक्रम् इत्यादि षड्चक्राणि अतिक्रम्य सहस्रारचक्रम् प्रति गच्छति, तदा
पुरुषेण सच्चिदानंद स्वरूपेण पुरुषेण नित्य शुद्ध बुद्ध मुक्त परम चैतन्य रूपेण पुरुषेण सार्थम मिलिता भवति तदा मनुष्य पूर्णः भवति पूर्णात् पूर्णम् मुदच्यते। अतः शक्ति सर्वदा शक्ति आवश्यकी भवति। सा शक्ति का सा शक्ति शंकराचार्य कथयति यथा प्रोफेसर प्रमोद चंद्र मिश्र महोदयेन उक्तम् दारु ब्रह्मणः आलोचन विषये अस्माभिः वारं वारं उक्तम् सर्वं रहस्यं पुरुषोत्तमस्य दीवानदानन्ति कुतो मनुष्यः सः पुरुषोत्तमः स्वयं परम ब्रह्म स्वरूपः और परम ब्रह्मस्य स्वरूप निर्धारणम् सहजन्मना भवति अतीव कष्टसाध्यं भवति। शंकराचार्यः कथयति परम ब्रह्म किं समग्रं जगत् जा परिचालयति काचन शक्ति विद्यते जा धारयति समग्रं जगत् एव धारयति परिचालयति सर्वेभ्यः आनन्दं प्रददाति सा भवति का सा भवति न तुरीया कापि त्वं दुरधिगमा निस्सीम महिमा दुराधिगम निस्सीम महिमा महामाया विश्वं भ्रमयति परम ब्रह्म महिषी सा एका परम ब्रह्म महिषी लादिनी शक्ति परम ब्रह्मणः लादिनी शक्ति जा समग्रम जगत एव चलय चालयति विश्वं भ्रमयति महामाया विश्वं भ्रमयति तुरीया कापि त्वं कापि नाम अनिर्वचनीया वाचा वर्णयितुं न शक्यते। अस्माभिः संप्रति आलोचना क्रियते वेदेषु कुत्र राधा नाम विद्यते भागवते राधा नाम विद्यते महाभारते राधा नाम विद्यते न वा रामायणे राधा नाम विद्यते न वा। अरे राधा नाम विद्यते न वा इति विषयः अन्यः किन्तु राधा तत्त्वं यदा वयं विवेचयामः राधा तत्त्वं सृष्टेः आरम्भकालतः एव विद्यते राधा महामाया विश्वमराति च सर्वसंपत्तिं धा धारयति च समग्रं विश्वं यमेव शक्तिः जा महामाया विश्वं भ्रमयति परं ब्रह्म महिषी परं ब्रह्मणः सत्ता नास्ति यदि साल्हादिनी शक्तिः तेन सार्धं संपृक्ता न भवति विजुक्ता यदि स्यात् तर्हि परं ब्रह्म निर्जीवः जडः किमपि कर्तुं न शक्नोति शिवशक्त्या जुगुतं यदि भवति शक्तः प्रभवितुं यमेव सा राधा शक्तिः राधा तत्त्वभूता काचन शक्तिः जयदेवः सर्वप्रथमम् एव जयदेवः कथयति राधा तत्त्वस्य व्याख्यानं कृत्वा सर्वे भवन्तः जानन्ति प्रमोदचन्द्रमिश्रमहोदयाः स्वयं जयदेव सदृशाः शृणु तदा जयदेव सरस्वतीं सरसकोमलकामक कान्तपदावलिं किं कथयति राधायाः किं कर्तव्यं राधायाः किं गुरुत्वं राधायाः का प्रासंगिकता का आवश्यकता। अरे बाबा जीवने यत् किमपि अस्माभिः प्राप्तव्यम् अस्ति तत् प्राप्तव्यम् अस्माभिः प्राप्तुं न शक्यते यदि अस्माभिः सार्धं राधा शक्तिः न स्यात्। सुहृदः अहं कथयामि जीवनस्य यात्रायां बहूनि स्टेशनानि आगमिष्यन्ति देर आर सो मेनी स्टेशन्स् बट डेस्टिनेशन इज वन गृहम् अस्माकं गृहं तु लक्ष्यं भवति तदेव लक्ष्यं सौम्य भित्ति औ तत् स्थानं प्रविष्टुं कः मार्गदर्शनं कर्तुं शक्नोति पुरुषः मार्गदर्शनं कर्तुं न शक्नोति। जयदेवः कथयति राधे गृहं प्रापय राधे गृहं प्रापय मेघैर्मेदुरमम्बरं वनभुवश्यामास्तमालद्रुमैर्नक्तं भीरुरयं त्वमेव तदिमं राधे गृहं पापय कः कथयति एकः वर्ष्यान् पुरुषः कथयति विवेकः कथयति नन्दः कथयति आनन्दमय पुरुषः कथयति पिता कथयति भ्राता कथयति सखा कथयति सर्वश्रेष्ठ विधाता कथयति अरे कृष्ण त्वं वितत्रस्थः किन्तु त्वं स्वकीयं गृहं एकाकी गन्तुं न शक्नोषि अतः हे राधे निवेदनं मया क्रियते गृहं प्रापय यू सो हिम दि वे सो दैट ही कैन रीच
the destination of the life. Somam vanam of the life. Hare Krishna Mahapatra Mahodayaha. Aham to kathayishyami. Te tu bhavanta eva bhavanti. Bhagavata purusaha. Bhagavata vidya vidyuti tanta karanaha. Shuddhanta karanaha purusaha. Te bhavanti parama vaishnavaha. Vishnu tattva jnataraha. Radha tattva jnataraha. Te jananti. Te kathayishyanti. Bhavantah jananti. Radha tattvam vina srushtehe. Srushti asambhava eva bhavati. Jivanam asampurnam bhavati. Atah radhe gruham prapaya aham tu etadeva vaktam icchami. Jadi vayam asmakam lakshastalam gantum icchamaha. Tarihi radhayaha aradhanam asmavihi kartavyam. No chet lakshastale pravishtum vayam samarthaha na bhavishyamaha. Rati cha sarva sampattim. Jivanasya samasta daiviki sampattim japratadati. Shara dha dharayati vishvam samagram iti dha. Atah radha. Atah idam tattvam. Jat tattvam asmabhyam sarvavidam. Sauhajyam aishwarjam saundarjam vaibhavam gauravam sauravam. Dattavata asit. Tatakim prachina juge nasit. Srishte prarambakale. Punah jat tattvam samagram vishvam dharayati sma. Dharayati dharayishyati. Tattattvam kim srushtehi parambhakale nasit. Anayaradhita iti bhagavate ugutam. Anuradha visaye nakhetra visaye radha. Radha tattvam tu sarvatra eva vidyate. Sarvatra. Jivanam vyartham bhavati radha tattvam vina. Jivanam sampurnam nabhavishyati radha tattvam vina. Adhyaham Vyasa Sri Parivara Pakyataha Idam Jat Ayujanam Kriyati Asya Ayujanasya Je Karna Dhara Swarupaha Asmakam Shishya Pravaraha Buddheshvara Mahodayaha Tevshyaha Aham Shuhakamanaha Vinivedayami Sarva Prathamam Jat Radha Tattva Madhari Krutya Eka Malochana Chakram Taihi Ayujitam Asmakam Gauravam Utkala Pradeshasya Gauravam Radha tattvasya suvistrutataya vyakhyanam jena kurtam sahabhavati utkalya kavihi jayadevaha. Sa Gita Govindasya karta kavihi jayadevaha eva bhavati. Tadanantaram amne agatya eva radha tattvasya visaya alochanam. Jayadevana radha tattvasya kinchid vyakhyanam kurtam. Radha tattva maditaha eva vidyate, sarvatra vedi vidyate, vyakarani vidyate, asmakam ramayane vidyate, mahabharate vidyate, upanishadu vidyate, shakti tattvam kutra nasti, ata shankaracharyena uktam, turiya kapitvam duradhigama nissima mahima, tava mahimayaha patantaram nasti, tulana nasti, mahamaya tvam mahamaya bhavati. Ataha yam bhavati saiva radha bhagavatasya rasa panchadhyajyam api radhayaha nirdesaha varam varam vyasa devena pratiyate je rasa krina pravinaha rasa krina tattva visaradaha te jananti ataha bhavatu atya bhavanta sarve etadeva janantu jat radham bina vayam destination lakshastale praveshtum na samarthaha etadartham nandaha anurodham karoti radhe gruham prapaya ittham nandanide satachalitayo pratyadva kunjatrumam radha vatavayur jayanti jamuna kulera kelaya tadanantaram radha gacchati krishnam nitva tadanantaram jalila bhavati Shalila bhavati, shansarasya lila, divya lila bhavati, jama sritya manava jivanam dhanyam bhavati, jam lilam drushtva. Rabindranath Tagore Mahodaya kathayati marite chahinami yai sundara bhuvani, manaver madhyami banchivara chai, yai swarcha kare yai puspita kanane, jivanta hrudaya madhe jadi sthana pai.
राधा न केवलं मार्गं दर्शयति अपितु सर्वेभ्यः प्राणान् प्रददाति सर्वान् जीवयति तत्र प्राणस्पन्दमेव सा जागरयति। अतः अद्भुतं तत्त्वमिदं ये अद्यस्य अद्भुत तत्त्वस्य वक्तारः तेपि अपूर्वः तेपि अद्भुतः हरे कृष्ण महापात्र महोदयः परम विद्वांसः ये अत्र संयुक्ताः विद्यन्ते वरिष्ठः विद्वांसः तेभ्यः अहं व्यासश्री परिवार पक्षतः नमांसि कार्तज्ञं विनिवेदयामि। ये कनिष्ठाः ये अस्माकं सुहृद्वराः ये सखायः ये अत्र दिल्लीतः प्रारभ्य पल्लीं यावत् उत्तरतः दक्षिणं यावत् पूर्वतः पश्चिमं यावत् सर्वत्र अत्र जनाः उपस्थिताः सन्ति सर्वेभ्यः मम नमोवाकं तथा शुभकामनाः विनिवेद्य विरमामि वितरात् धन्यवादाः नमस्कारः। वयं धन्याः आचार्याः भवतां मुखारविन्दात् राधा तत्त्वं श्रुत्वा। वयं सर्वेपि तत्र जानीमः यत् राधा गृहं प्रापयति कृष्णं। अत्र राधा न गृहं प्रापयति अपि तु रसं दर्शयति। रसः एव परमात्मा परमब्रह्मत्वं भवति। तत्र राधा द्वारा एव भगवत् सत्ता प्राप्तिः जायते इति अत्र भक्तिविदः वदन्ति। तत्र यदा रतिः भगवत् विषयिणी भवति तदा भावः इति उच्यते, भक्तिः इति कथ्यते। भक्तितः तत्र भगवत् रतिः उत्पद्यते, ततः प्रेम, प्रेम्णः प्रणयः, प्रणयात् मानः, मानात् स्नेहः, स्नेहात् रागः, रागात् अनुरागः, अनुरागात् महाभावः, महाभावः एव श्रीराधातत्त्वम् इति उच्यते। सा एव लादिनी शक्तिः, स्वरूपशक्तिः भगवतः भवति। एवं रसो वैशः रसं ह्येवायं लब्ध्वा जीवानन् लब्ध्वा नन्दी भवति इति यथा चैतरी उपनिषदि उच्यते, तत्र भगवत्तत्त्वस्य सम्प्राप्त्यनन्तरं तत्र परब्रह्मणि एव लीयते जीवात्मा इति वयं जानीमः। एवं एतादृशरहस्यमयतत्त्वस्य आविष्कारं करिष्यन्ति अस्माभिः सह उपस्थिताः भागवतपुरुषाः आचार्याः हरे कृष्ण महापात्र महाभागाः आचार्याः शतपथीमहोदयाः राधातत्त्वस्य विश्लेषणं कृतवन्तः। अत्र भागवतपुरुषाणां मुखारविन्दात् राधातत्त्वं शृण्मः। आचार्याः हरे कृष्ण महापात्र महोदयाः निवेद्यन्ते उभौ तु हरे कृष्णौ एव, तत्र हरे कलौ नास्ति एव नास्ति एव, तत्र कृष्णनाम विना अन्यत् किमपि नास्ति। अतः हरे कृष्ण स्वरूपिणौ द्वौ भागवतपुरुषौ अत्र स्तः। प्रमोदचन्द्रमिश्रमहोदयाः अपि भागवतपुरुषाः आसन्। एतेषां मुखारविन्दात् राधातत्त्वं वयं श्रुतवन्तः। इदानीम् अहम् आचार्य हरे कृष्ण महापात्र महाभागेभ्यः निवेदयामि यत् विषयस्य उपस्थापनां कृत्वा अस्मान् कृतार्थयन्तु इति। नमस्त भाई, वंदे वंदे हम श्री गुरु श्री युत पद कमलम श्री गुरु वैष्णवांश्च श्री रूपम साग्र जातम सगण रघुनाथान्वितं तं सजीवं साद्वैतं सावधूतं परिजन सहितं कृष्ण चैतन्य देवं श्री राधा कृष्ण पादान सहगण ललिता श्री विशाखान्वितांश्च नीलाचल निवासाय नित्याय परमात्मने बलभद्र सुभद्राभ्याम जगन्नाथाय ते नमः। जाग्रस्वप्न सुषुप्ति सुस्फुरतु मे राधा पदाब्जच्छटा वैकुंठे नरके थवा मम गति नान्यास्तु राधा विना। राधा केलि कथा सुधां बुधिमह वीचीभिरन्दोलिते कालिंदी तटकुंज मंदिर बरा लिंदी मनो बिंदतु। मान्या संस्कृत जगत गर्भ गौरव भूता विद्वत कदम्बस्य परम वैभव स्तंभाय मानाः। कुलपति चराः अस्याम सभायाम सभापतित्वेन भासमानाः।
आचार्यः वाग्मी प्रवरः हरे कृष्ण शतपथी महोदयः किंच विशिष्टा काव्यशास्त्रविदः परम सहृदयः आचार्यः प्रमोद चंद्र मिश्र महोदयः निरंतरं प्रवर्तमानस्यास्य सारस्वत कार्यक्रमस्य समन्वयकः मनीषी मणयः आचार्यः बुद्धेश्वर षडंगी महोदयः संयोजकः प्रतिभा भास्करः मित्रवरः डॉक्टर सोमनाथ दास महोदयः किंच कार्यक्रमं इमं अंतर्जाल माध्यमेन राजमानः सुगृहीत नामधेयः सर्वेपि सुधियः अहम् आत्मनः सौभाग्यं प्रकटयन् अभिवन्दे सर्वानपि विदुषः एतादृशस्य गभीरस्य परमरहस्यमयस्य तत्त्वस्य उद्घाटने प्रवचने नाहं योग्यतां विभर्मि तथापि विदुषां करुणया भगवत्याः श्रीराधिकायाः अनुकम्पया किमपि तदीयं तत्त्वं प्रकटयितुम् एषः अवसरः लब्ध इति आत्मनः धन्यतां प्रकाशयन् विदुषां पुरतः किमपि वक्तुं शमीहे कामस्य नेन्द्रिय प्रीति लाभो जीवेत जावता जीवस्य तत्व जिज्ञासा नार्थो यश्चेह कर्मभिः श्रीमद्भागवतं ब्रवीति तत्व जिज्ञासा एव जीवन धारणस्य फलं वर्तते न तु कर्माणि जीवस्य तत्व जिज्ञासा नार्थो यश्चेह कर्मभिः कर्मभिः बहुभिः कर्मभिः क्रियमाणे कृतेर्वा कस्यचित् जीवनं सफलं न भवति तत्व जिज्ञासा एव जीवनं सफलीकरोति जीवनस्य महत्त्वं प्रख्यापयति तत्व जिज्ञासा एव तच्च तत्त्वं एकमपि अधिकारी भेदा त्रिधा भाषते तदुक्तं श्रीमद्भागवते वदन्ति तत्तत्त्वविदः तत्त्वं यज्ज्ञानवद्वयम् ब्रह्मेति परमात्मेति भगवान् इति शब्द्यते तत्रैव श्रीधरस्वामिना व्याख्यातम् ननु तत्त्वविदोपि विगीत वचना एव न तस्यैव तत्त्वस्य नामान्तरे अभिधानात् एकमेव तत्त्वं नामान्तरेण अभिधीयते किंतत् न यज्ज्ञानं नाम तच्च तद्ज्ञानं नाम तच्च अद्वयम् औपनिषदि हि ब्रह्मेति नाम ज्ञानीभिः तदेव तत्त्वं ब्रह्मत्वेन व्यपदिश्यते हिरण्यगर्भैः नाम योगिभिः परमात्मेति सात्वती नाम भक्तिः भगवान् इति शब्द्यते अभिधीयते अधिकारी भेदात् एकस्यैव तत्त्वस्य ब्रह्म परमात्म भगवत् शब्दभेदेन अभिधानं भवति इति शास्त्रकृताम् आशय तत्र ज्ञानिनां मते ज्ञानं निराकारं ज्ञातृ ज्ञेयादि विभागशून्यं चित् सामान्यम् एव तदेव तत्त्वं योगिनां मते परमात्मस्वरूपं परमात्मा ज्ञानरूपम् अपि ज्ञानमात्रम् अपि साक्षित्व अन्तर्यामित्वादि ज्ञानविशेषस्य आश्रयभूतः वर्तते परमात्मा भक्तानां तु भगवतः ज्ञानमात्रत्वे अपि भगवत् शब्दवाच्यानां षडैश्वर्य रूपाणां गुणानां स्वरूप रूप गुण शक्ति लीलादि अनेक धर्माणां तस्मिन् आश्रयता वर्तते भगवती अर्थात सर्वासां शक्तीनां आश्रयभूतं यत् तत्त्वं तदेव तत्त्वं भगवान् इति भक्ते अभिधीयते ब्रह्मणः सर्वशक्ति समाविष्कृतं स्वरूपं भगवान् इति
श्रीमद्भागवत आशय तदुक्तम श्रीमद्भागवते चतुर्थ स्कंदे ध्रुवं पति उपदिशता स्वयं भुवेन मनुना तुम प्रत्यगात्मनि तदा भगवत्यनंत आनंद मात्र उपपन्न समस्त शक्तु भक्तिं विधाय परमांशन केर विद्या ग्रंथिं विभेद्यसि ममाहमिति प्ररूढ़ अत्र उच्यते आनंद मात्र उपपन्न समस्त शक्तु आनंद मात्रम यद ब्रह्म सैव भगवान यदा तस्मिन् समस्ता शक्तय उपपन्ना भवन्ति परिपूर्णा भवन्ति यदा सर्वासाम शक्तिनाम पूर्णतया परिप्रकाश भवति तदेव निर्धर्मकम् तत्त्वम् भगवत्वेन उच्यते भागवतीः आनंद मात्र उपपन्न समस्त शक्तु नेदम् किमपि नवीनम् तथ्यम् उपनिषदपि कथयति न तस्य कार्यम् करणं च विद्यते न तस्समस्ताभ्यधिकश्च दृश्यते परास्य शक्तिर् विविधैव श्रूयते स्वाभाविकी ज्ञान बल क्रिया च इति श्वेता श्वेतर वचनम् परास्य शक्तिर् विविधैव श्रूयते अस्य शक्ति पराशक्ति विविधा श्रूयते सा शक्ति स्वाभाविकी वर्तते ज्ञान बल क्रिया च ज्ञान रूपा वर्तते बल रूपा वर्तते क्रिया रूपा वर्तते स्वाभाविकी वर्तते यथा अग्ने दाहिका शक्ति स्वाभाविकी वर्तते लौह खंडस्य अग्नि संपर्केण यत दाहकत्वं जायते तत्तु औपाधिकम् परंतु बन्ने यत दाहकत्वं या दाहिका शक्ति सा स्वाभाविकी वर्तते परम ब्रह्मण परस्य ब्रह्मण यम शक्ति एताः शक्तयः स्वाभाविक्या भवन्ति अतः पुनः श्वेता श्वेतरे कथ्यते ते ध्यान योगानु गता अपश्यन् देवात्म शक्तिं सुगुणेर निगूढ़ाम यह कारणानि निखिलानि तानि कालात्मयुक्तानि अधितिष्ठत्येक देवात्म शक्तिं सुगुणेर निगूढ़ाम ते ऋषयः सुगुणे ही अपश्यन् इमां शक्तिम अपश्यन् साक्षात कृतवंत या शक्ति निगूढ़ा वर्तते गोपनीया वर्तते परम रहस्यमयी वर्तते अतः शक्ति तत्वस्य विचारः ब्रह्मणः शक्तिनाम परिप्रकाशः उपनिषद प्रमाणकः वर्तते विष्णु पुराणे शक्तिनाम विभागः कृतः वर्तते विष्णु शक्ति परा प्रोक्ता क्षेत्रज्ञाख्या तथा परा अविद्या कर्म संज्ञान्या तृतीया शक्ति निश्यते अत्र भगवत शक्ते भागत्रयं व्यक्ति कृतम् एका पराशक्ति वर्तते अपरा क्षेत्रज्ञ शक्ति वर्तते अन्या च अविद्या कर्म संज्ञा नाम बहिरंगा माया शक्ति त्रिगुणमयी शक्ति वर्तते एवं रूपेण भगवत शक्ते त्रैविध्यम प्रादर्शी विष्णु पुराणे तत्र प्रथमा वर्तते पराशक्ति एवमेव पराशक्ति अंतरंगा शक्तित्वेन स्वरूप शक्तित्वेन चित्शक्तित्वेन अपि अभिधीयते विज्ञे इयं पराशक्ति अपि पुनः त्रैविध्यं भजते यतः भगवतः भगवान सच्चिदानंद वर्तते सत् चित् आनंद रूपस्य घनीभूतो विग्रह वर्तते अतः भगवतः पराशक्तिरपि सदंशे संधिनी इदंशे संबीत आनंदांशे च लादिनी इति व्यपदिश्यते तदुक्तम श्री चैतन्य चरितामृते सच्चित् आनंदमय कृष्णेर स्वरूप अतेव स्वरूप शक्ति हय तीन रूप आनंदांशे लादिनी सदंशे संधिनी इदंशे संबीत तारे ज्ञान करिमानी अयं च विभागः एतानि च नामानि विष्णु पुराणे अपि स्पष्टीकृतानि लादिनी संधिनी संवित् त्वयि एका सर्वसंस्थितो ह्लाद तापकरी मिश्रा त्वयि नो गुणवर्जिते लादिनी संधिनी संवित् त्वयि एका सर्वसंस्थितो सर्वसंस्थितो सर्वस्य विश्वस्य संस्थितो आधारभूते त्वयि च
लादिनी संधिनी संबित तिस्र शक्तय वर्तन्ते, या तो बहिरंगा शक्ति गुणमयी शक्ति सातु त्वत्तः दूरे वर्तते। यद्यपि बहिरंगायाः शक्तेः आशय परंतु भगवन्तं स्प्रष्टुं सा शक्ति न प्रभवति, तस्मात् दूरे एव तिष्ठति इति कथयति लाद तापकरी मिश्रा त्वयिनो गुणवर्जिते। तत्र संधिनी संवित लादिनी एतासां तिसृणां शक्तिनां यः विभागः स एवं प्रादर्शी यत् सदैव सौम्य इदमग्र आसीत् इत्यादि उपनिषद वचने सत्ता रूपोपि परम सत्ता रूपोपि भगवान यया सत्तां दधाति धारयति च सा संधिनी वर्तते। संविद रूपोपि दया संवेत्ति संवेदयति च सा संविशक्ति वर्तते। तथा श्लाद रूपोपि परमानंद रूपोपि यया श्लादते श्लादयति च विश्वं निखिल भक्त जातम् श्लाहलादिनी वर्तते। अत्र उत्तरोत्तर गुणोत्कर्षेण संधिनी संवित लादिनी इति क्रमो बोध्यः। संधिन्या सकाशात् संवितः श्रेष्ठ्यम्, उभयो सकाशात् लादिन्या अपि श्रेष्ठ्यम्। तत्र लादिनी शक्ति विषये एवं उक्तम् लादिनी कराये कृष्णे आनन्दाश्वादन लादिनी द्वारा करे भक्तेर पोषण। लादिनी सार प्रेम प्रेमसार भाव भावेर परम काष्ठा नाम महाभाव। महाभाव स्वरूपा श्री राधा ठाकुराणी सर्वगुण खानी कृष्ण कांता शिरोमणि। तत्र शिराधिका काचन नारी नास्ति, श्रीकृष्ण प्रेमणः मूर्तिमत् स्वरूपम्। यदि श्रीकृष्ण प्रेमा मूर्तिमत् किमपि स्वरूपम् निधाय उपतिष्ठेत सैव भवति राधा, सैव राधा कृष्ण प्रेमणः मूर्तिमत् मूर्तिमान विग्रह। श्रीकृष्ण प्रेमणः साक्षात् मूर्ति ही भवति, स्वरूप भूता वर्तते विग्रहवती वर्तते या सा श्री राधा। अतएव उच्यते प्रेमेर प्रेमेर ना प्रेमेर परम काष्ठा भाव भावस्य अपि श्रेष्ठ्यम् महाभाव। महाभावस्य मूर्तिमति स्वरूपम् मूर्तिमत् स्वरूपम् दधाति भगवती श्री राधिका। कृष्णेन आराध्यते इति राधा, आराध्यते श्रीकृष्णम् इति राधा नाम आराधन कर्तृत्वम् आराधन कर्मत्वम् उभयंगपि यस्यां वर्तते आराधनाया मूर्तिमत् स्वरूपम् विभर्ति सैव राधा वर्तते। साम रहस्य उपनिषदि एवं उच्यते अनादिरयं पुरुष एक एवास्ति तदेवं रूपं द्विधा विधाय समाराधन तत्पर अभवत्। स्वकीयं रूपं द्विधा विधाय आराधन आराधक आराध्य रूपेण प्राकट्यम् अभजत अयं परमः पुरुषः तस्मात् तां राधां रसिकानन्दां वेद विदो विदुः। तत्र ब्रजे प्रसिद्धासु त्रिशतकोटि गोपीषु कलारूपाः तत्र षोडश सहस्राणि गोप्यः प्रसिद्धाः ताश्वपि तत्र अष्टौ गोप्यः प्रामुख्यं बिभ्रति यथा चंद्रावली श्यामला शैव्या पद्मा शिराधिका ललिता विशाखा भद्रा इमे अष्टावेव सर्वमुख्या। ताशु चंद्रावली राधिके द्वे सर्वश्रेष्ठे, तयोरपि शिराधिकेव परम मुख्येति सर्वशास्त्र विनिर्णयः। यथा राधा प्रिया विष्णुः तस्या कुण्डं प्रियं तथा सर्वगोपीषु सैवैका विष्णुरत्यंत वल्लभा इति पद्मपुराणात्। देवी कृष्णमयी प्रोक्ता राधिका परदेवता सर्वलक्ष्मयी सर्व कांति सम्मोहिनी परा इति बृहद गौतमीय तंत्रात्। राधया माधवो देवो माधवे नच राधिका विभ्राजन्ते जनेस्वा इति रूप परिशिष्टात्। आत्मा तु राधिका तस्य तैव रमणादशु आत्मा रामतया प्राज्ञी प्रोच्यते गूढवेदिवीति स्कंद पुराणात्। कृष्ण प्राणाधि देवी सा तदधीनो विभुर्यतः राशेश्वरी तस्य नित्यं तया घीनो नतिष्ठति इति
देवी भागवतात् रासोद्दोच्चारणात् भक्तो याति मुक्तिं सुदुर्लभाम् धासोद्दोच्चारणात् दुर्गे धावत्येव हरे पदंगिति ब्रह्म वैवर्त पुराणात् एतानि प्रमाणानि तत्र सर्वासु गोपीसु भगवत्याः राधिकायाः प्राधान्यं प्राथम्यं च विशदयन्ति। एवं पुराणेषु तंत्रेषु काव्येषु सत्यपि श्री राधिकायाः लीला विलासे महात्म विनिर्णये श्रीमद् भागवते महापुराणे तस्याः नाम्नः अनुल्लेखात् नैके संशेरते विद्वांस तत्र इदं वक्तव्यं यत् श्रीमद् भागवते वृंदावने श्रीकृष्ण कांता रूपासु गोपीसु एकस्याः अपि गोप्याः नाम्नः उल्लेख अभविष्यत् तर्हि श्रीराधिकाया अनुल्लेखः शंकां उदपादयिष्यत्। श्रीमद् भागवते तत्र मातरं यशोदां रोहिणीं परिहाय कांता रूपासु गोपीसु मातृरूपत्वेन यशोदायाः श्री रोहिण्याश्च नाम उल्लिखितं, परन्तु कांता रूपाणां गोपीनां मध्ये कस्याः अपि एकस्याः गोप्या नाम नोट्टङ्कितम्। अतः गोपी रूपत्वेन कांता रूपाः गोप्यः वर्तन्ते इति विशदीकृतम्, परन्तु कांता रूपाणां गोपीनां मध्ये कस्याः एकस्याः अपि नाम नास्ति। तत्र विद्वांसः शास्त्रविदः रहस्यविदः एवं चिन्तयन्ति यत् किञ्च तत्र परमतत्त्वस्य व्यञ्जनावृत्तिगम्यत्वेन तत्र माहात्म्यं विशदीकृतं भवति इति सङ्गिरन्ते सुधियः। तदुक्तं तत्र विशुद्धरसदीपिकायां साक्षान् नाम अनुक्तिश्च विपक्षादि समुदाय गोपनीयत्वात् रसिकानां मते व्यञ्जनाया एव मुख्यत्वं न तु मुख्याया। किञ्च यदा श्री शुकदेवः श्रीमद्भागवतं व्याजष्ट तदा तस्य हृदये सर्वाः गोप्यः प्रकटिताः, तम् एवं तत्र निवेदयन् अस्माकं कथाम् एतेषां ऋषीणां सदसि तत्र भवान् न कथयतु अस्म तत्र गोप्यः स्वप्रेम प्रकाशने लज्जन्ति। तत्र अस्माकं कथाम् अस्यां सभायां सदसि न प्रकाशनीया वर्तते। तथापि सुखदेवः तत्र भाव संयुक्तेन चेतसा गोपिकानां लीला प्रकाशयत्, परन्तु लीला प्रकाश्य एवं समचिन्तय यत् लीला तु प्रकाशिता नामानि तु मया गोपनीयानि। तदुक्तं यत् तैः तत्र सुखदेवेन उक्तं तत्र इतुन्मत्तवचो गोप्यः कृष्णान्वेषणकातरा लीला भगवतस्तास्ता हेनुचक्रुस्तदात्मिका इति श्लोकं व्याख्याय तत्र सारार्थदर्शिनी टीकायाम् एवं कथयति टीकाकारः, नो नः कथा वदसदस्विति सदस्विति तन्निषिद्धो, नो नः कथा वदसदस्विति तन्निषिद्धो प्यानन्दनिघ्न इहता यदवोचमेव, प्यानन्द निघ्न इहता यदवोचमेव, नामानि तु प्रथयितास्मि तदत्र नासा मिथ्यं मुनिर्मनसि सम्प्रति निश्चिकाय, नामानि तु प्रथयितास्मि तदत्र नासा मिथ्यं मुनि सथं मिथ्यं मुनिर्मनसि सम्प्रति निश्चिकाय। तत्र यद्यपि गोपीभिः निषिद्धोऽपि शुकदेवः गोपिकानां कथाः प्राकाशयत्, तथापि निषिद्धत्वेन निषेधितत्वेन तासां नामानि न प्राकाशयति इति तत्र तत्त्वविदः वदन्ति। किञ्च यदा भगवत्पाद शंकराचार्य यथा कथयति वास्कलिना च बाध्वः पृष्टः सन् अवचनेनैव ब्रह्म प्रोवाच इति श्रूयते। यदा वास्कली पुनः पुनः पृष्टवान् ब्रह्मणः तत्त्वं कथयतु इति, तत्र बाध्वः पृष्टोऽपि बाध्व महर्षि अवचनेनैव ब्रह्म प्रोवाच इति श्रूयते, तदेव उच्यते एतनमेव तस्य अशब्दवेद्यत्वं सूचयत् आस्ति यथा ऋषिणा वास्कलिना ब्रह्मस्वरूपविषये बाध्वमुनिः पृष्टोऽपि मौनेनैव व्याख्यत। अतः
श्री हरे तत् टीकायांग उक्तम तत्र रसदी पिकायाम हरे रात्मत्वेन वक्षमाणायः परपर ब्रह्मभूतायः मनो बचो अगोचरायः अनिर्देश्यात् गौरवाच्य नानुक्तिरिति मुनीन्द्राभिप्रायः। मित्रवरेण सोमनाथ महोदय ने उक्तम यत् श्रीराधिकाया स्मरणे शुकदेवस्य मूर्छा आनंद मूर्छा जायते। शुकदेवः श्रीराधिकायाः परम भक्तः राधा स्मरण मात्रेण मूर्छा षाण्वासिकी भवेत् नोच्चारित मत स्पष्टम परीक्षित हि तत्र सप्ताहाभ्यंतरे श्रीमद् भागवतम कथनीयम अनया प्रतिज्ञया निबद्ध शुकदेव श्री राधा नाम साक्षात् न स्मरति परंतु स्मरति एव। तत्र रासपंचाध्याय यथोक्तम अनया राधितो नूनं भगवान हरिश्वर यदा श्रीकृष्णः रासलीलायाम् अंतर्हितः अभवत् तदा गोप्यः तम् अन्विष्यन्त्यः यदा वने व्रजन्ति तदा श्रीकृष्णेन साकम् अपरायः कस्याचित् गोप्याः पदचिह्नानि दृष्ट्वा सा तु राधिकैव राधिकायाः एव इमानि पदचिह्नानि इति निश्चिन्वन्ति परंतु गोपनीयत्वेन तस्या नाम न प्रकाश्य अनया राधितो नूनम भगवान हरिर्ष अनया राधितः आराधितः इत्येव तत्र व्याख्यानं वर्तते। तत्र राधितः भवतु आराधितः भवतु अतएव किञ्च राधा सहजातास्य इति व्याख्याने तारकादिभ्य इतच तदस्य संजातमिति तारकादिभ्य इतच इति राधित पदं व्याकुर्वति तत्त्वविदः। तथा ही राधा कृष्ण विहारे हेतुभूता वर्तते तया सह विहारो पी विहारः अति गोपनीयत्वात् नोक्तः। किञ्च शुकदेवेन मंगलाचरणे एव तत्र प्रसंगांतरेण संकेतेन श्रेष्ठ देवी स्मृता वर्तते। नमो नमस्ते स्तृषभाय सात्वतम विदूर काष्ठाय मुहु कुयोगिनाम निरस्त साम्याति श्रये नराधसा शोधामणि ब्रह्मणि रंस्यते नमः। निरस्त साम्याति श्रये नराधसा तत्र राध शब्द शक्तिवाचक वर्तते। राध संसिद्धो इति धातो एव सर्वधातुभ्य असुनेति औनादिकेन प्रत्ययेन निष्पन्न एष राध शब्द शक्तिं कथयति ऐश्वर्यं ब्रवीति। सर्वेश्वर्य संपन्न श्रीकृष्ण ब्रह्मभूते स्वकीये धाम्नि विहरति इत्यत्र परमेश्वर्यस्य कृते परमायाः शक्तेः कृते राधशब्दं प्रयुज्य तत्र शुकदेवः श्रेष्ठदेव्या श्रीराधिकाया एव समुल्लेखं संकेतेन व्यञ्जनावृत्त्या अकरोत् इत्यत्र नास्ति संक्षिति लेशः। निरस्त साम्याति स्वयेन राधसा शोधामणि ब्रह्मणि रंस्यते नमः। अतः श्री शुकदेव श्रीमद् भागवते श्रेष्ठ देवीं परम गोपनीयत्वेन स्मरति तत्र व्यञ्जनावृत्त्या प्रकाशयति रसस्य परम गोपनीयत्वेन सहृदय हृदयेक वेद्यत्वेन। अतएव तत्र श्रीमद् भागवते राधा नाम्न अनुल्लेखेपि तत्र श्रीराधायाः यत् वैशिष्ट्यं प्राथम्यं च वरीवर्ति न तत्र कश्चन विसंवादः न तत्र संशयलेशः। तत्र सर्वासु गोपीषु श्रीराधिकायाः यत् प्राथम्यं वर्तते यत् गोप्यः गोपीना गोपीषु यूथेश्वर्यः प्रमुखाः सन्ति यूथेश्वरीषु अपि तत्र अधिका समा लघुभूतेन त्रिधा भेदः वर्तते। प्रत्येकम् अपि अधिकाया भेदे अपि आत्यन्तिकी अधिका आपेक्षिकी अधिका इति भेदद्वयं दृश्यते। तत्र आत्यन्तिकी अधिका तु केवलम् एव राधिकायां वर्तते उच्यते सर्वथैव समुर्धा जा सा स्यात् आत्यन्तिका अधिका सा राधा सा तु मध्ये एव दत्रान्या सदृशी व्रजे। एकं तत्र एकं श्लोकम् उदा कथयामि। तत्र सर्वासु गोपीषु राधिकाया यत् प्राथम्यं सर्वासु शक्तिषु तत्र महिषी रूपाः शक्तये भवन्तु लक्ष्मी रूपाः भवन्तु वा गोपी रूपाः भवन्तु तावद् भद्रा वदति चटुलं
फुल्लतामेति पाली शालीनत्वं त्यजति विमला श्यामलाहं करोति स्वैरं चंद्रा बलिरपि चलत्युन्नमज्योतमांगं यावत् कर्णे नहि निविशते हन्तराधेति मन्त्रः यावत् कर्णे नहि निविशते हन्तराधेति मन्त्रः यदा राधा इति मन्त्रः यावत् पर्यन्तं न निविष्टः वर्तते तावत् गोपी अन्यासाम गोपी नाम गर्व गौरवम समुदेति। अतः भगवत्या श्री राधिकायाः अस्मिन् पावने अवसरे इति महनीयं रहस्यम अधिकृत्य तत्र मम कृते कश्चन अवसर लब्धः। पवित्रा राधा श्री राधाष्टमी समागत प्रायः वर्तते। एतादृशे सुयोगे विदुषां समवाये श्रद्धावतां तत्र पुरतः इदं महनीयं तत्त्वं गोपनीयं तत्त्वं अधिकृत्य तत्र श्रीराधिकायाः स्मरणस्य कृते कश्चन सौभाग्यपूर्णः अवसर एष लब्ध इति कृत्वा तत्र संयोजकानां समन्वयकानां सभापतीनां समेषां च कृते पुनः पुनः कार्तज्ञं विज्ञापयामि। अन्ते च एकमेव श्लोकं समुच्चारयन् अत्र समाप्तिम् आचरामि। कृपयति यदि राधा कृपयति यदि राधा बाधिता शेष बाधा किम परमवशिष्टं पुष्टिमर्यादयोर्मे किम परमवशिष्टं पुष्टिमर्यादयोर्मे यदि वदति च किञ्चित् स्मेरहासोदितश्री यदि वदति च किञ्चित् स्मेरहासोदितश्री द्विजवरमणिपङ्क्त्या मुक्तिशुक्त्या तदा किम् द्विजवरमणिपङ्क्त्या मुक्तिशुक्त्या तदा किम् एवं रूपेण मह्यम् अवसरं दत्तवद्भ्यः सर्वेभ्यः तत्र कार्यकर्तृभ्यः सभापतिसहितेभ्यः तत्र सर्वेभ्यः सुधीभ्यः श्रोतृवर्गेभ्यः स्वीयं कार्तव्यम् आधमर्ण्यं पुनः पुनः विज्ञापयन् स्वीयां वाचम् अवसायामि। धन्यवादाः। नमो नमः सर्वेभ्य नमो नमः। जयति श्री राधा। साधु साधु साधु। बहु शोभनम्। धन्यवादाः आचार्याः। वयं सर्वेपि धन्यधन्याः भवतां मधुरकण्ठात् वयं सङ्गीतरूपेण राधातत्त्वं श्रुतवन्तः। भवतां वाचनिकेषु भवतां शब्देषु व्याकरणप्रौढिमा तत्र अस्माभिः आदलिता। वयं सर्वेपि धन्याः। राधातत्त्वं यथा भवद्भिः संक्षेपेण उपस्थापितं तेन वयं सर्वेपि तस्याः लाभिनी शक्तेः अनुगताः सञ्जाताः श्रीकृष्णतत्त्वं प्राप्तवन्तः इति अनुमिन्वामः। तत्र राधातत्त्वस्य व्याख्यानं राधा शब्दस्य परिशीलनं सर्वमपि भवद्भिः विहितं। वयं सर्वे जानीमः यत् प्रायशः केचन समालोचकाः वदन्ति यत् राधातत्त्वमिदं सप्तमशतकं यावत् कदाचित् नासीत्, परन्तु परवर्तिकाले पुराणेषु काव्येषु अन्येषु च अलङ्कारग्रन्थेषु अत्र अस्य विशिष्टरूपेण व्याख्यानं प्रस्तुतीकरणं च तत्र पौराणिकैः कृतं वर्तते। विशिष्टतया द्वादशशतकात् पूर्वमेव राधातत्त्वस्य विकासः सञ्जातः, यथा जयदेव विद्यापति साहित्यरचनायाः पूर्वमेव प्रेमलक्षणा भक्तिः इति यदा प्रारब्धा ततः प्रारभ्य एतत् राधातत्त्वं प्रसारितं वर्तते। राधा भक्तिः श्रीकृष्णभक्तिः एव भवति। तत्र ब्रह्मवैवर्तपुराणे राधातत्त्वस्य व्याख्यानमेवम् एवं कृतं वर्तते। रेफो हि कोटिजन्मान्धः जन्माघं कर्मभोगशुभाशुभम् आकारो गर्भवासं च मृत्युं च रोगमृत्सुजं रेफो हि निश्चलां भक्तिं दास्यं कृष्णपदाम्बुजं सर्वेप्सितं सदानन्दं सर्वसिद्धौघमीश्वरम् धकारः सहवासं च तत्तुल्यं कालमेव च ददाति यार्ष्णिसारूप्यं तत्त्वज्ञानं हरेः स्वयम्। अपि च तत्र उक्तम् आकारः तेजसो राशिं दानं शक्तिं हरौ तथा
योग शक्तिं योग मृत्युं सर्ग सर्वकालं हरिस्मृतम् इति। एवं पद्मपुराणे देवी भागवतेपि राधायाः विषये बहुधा तत्त्वानि प्राप्यन्ते। गर्गसंहितायामपि उच्यते रमया तु रकारस्यात् आदिगोपिका इति गोपिकासु राधिकायाः आद्यस्थानं भवति। धकारो धरया हि स्यात् आकारो विरजा नदी श्रीकृष्णस्य परस्यापि चतुर्धा तेजसो भवत्। लीलाभुः श्रीश्च विरजा चतस्रः पत्न्य एव हि संप्रलीनाश्च तः सर्वा राधायां कृष्णमन्दिरे परिपूर्णतमां राधां तस्मात् आहुः मनीषिणः राधा कृष्णेति हे गोप ये जपन्ति पुनः पुनः चतुष्पदार्थं किं तेषां साक्षात् कृष्णोऽपि लभ्यते। ये राधा तत्त्वं जानन्ति ते कृष्णमपि प्राप्नुवन्ति। श्रीकृष्णस्य परमतत्त्वस्य रसस्य परं ब्रह्मणः सम्प्राप्तिः जीवेन तथा प्राप्यते यदि राधा तत्त्वस्य प्रेमलक्षणा भक्त्या उल्लेखनं तत्र जपः क्रियते। प्रेमलक्षणया भक्त्या राधा तत्त्वस्य उपासना यदा क्रियते तदा सा प्राप्यते श्रीकृष्णः अपि प्राप्यते। तुमत्वम् इच्छसि यथा कृष्णं तथा त्वां मधुसूदनः उभयोः भेदरहितं तेजस्त्वेकं द्विधा जनैः इति उभयोः मध्ये कोऽपि भेदः नास्ति। एवं नैकानि तत्त्वानि तत्र पुराणेषु स्कन्दपुराणे अन्यत्र काव्येषु अन्यत्र उपपुराणेषु अपि राधातत्त्वं वर्तते। आचार्याः संक्षेपेण यद् उपस्थापितवन्तः तत् सर्वमपि अस्माकं कृते पन्थदीपतुल्यं भवति इति अत्र नास्ति सन्देहस्य लेशोऽप्यवकाशः। वयं सर्वेऽपि कृतकृत्याः वयं सर्वेऽपि धन्यधन्याः भागवतपुरुषाणां मुखारविन्दात् राधातत्त्वं श्रुत्वा। आचार्याः हरे कृष्ण सतपति महाभागाः अपि तत्र राधिका कथं जीवात्मानं परमात्मानं प्रति नयति आचार्याणाम् एकम् आर्टिकल् मया पठितं कथं तत्र मूलाधारतः तत्र सहस्रारचक्रं प्रति तत्र अस्मिन् नाडिकासु तत्र गतिः भवति जीवात्मनः तेन तत्र राधाकृष्णयोः मेलनं भवति तैः प्रतिपादितम् आसीत् एकत्र आर्टिकल् मध्ये मया पठितं। तत् सर्वमपि यदा वयं पुङ्खानुपुङ्खतया परिशीलयामः तर्हि राधातत्त्वं सम्यक् जानीमः तेन च अपूर्वम् आनन्दम् अपूर्वम् आह्लादनं वयं प्राप्स्यामः एवं च अस्माकं मुक्तिः भविष्यति परमात्मानं लब्ध्वा इति संक्षेपेण एतद् वक्तव्यम् अस्ति। वयं सर्वेऽपि धन्याः पुनः पुनः आचार्याणां कृते कृतज्ञताः विनिवेदयामि अपि च अत्र सभान्ते समागतानां सर्वेषामपि अतिथीनां कृते कृतज्ञता विनिवेदनार्थं तत्र धन्यवादसमर्पणार्थं च आचार्येभ्यः बुद्धेश्वर षडङ्गी महोदयेभ्यः निवेदयामि। अस्माभिः श्रुतमेव अत्यन्तं गुरुहं तत्त्वं श्रीराधातत्त्वं दार्शनिकां सिद्धान्तानुसारेण भगवान् कृष्णः स्वयमेव मानवानां शरीररूपः पञ्चमहाभूतेष्वेव तेषां स्थितिः भगवती राधिका आह्लादिनी शक्ति सदा सर्वदा एव अस्मान् चालयति मार्गं दर्शयति अस्माकम् ऐकं पारलौकिकं च सुखं ददाति नास्ति तु सत्यसेव सर्वम् एतादृशं तत्त्वं तस्मिन् तत्त्वे प्राणः आचार्यः हरिकृष्णमहापात्रमहोदयः कदाचित् सौभाग्यवन्तः जनाः एव संसारं प्रति आगच्छन्ति राधाकृष्णयोः या अपूर्वा लीला वर्तते तां लीलामुरधिकृत्य एव स्वकीयं व्याख्यानं स्वकीयम् अध्यापनं स्वकीयं गवेषणं कुर्वन्ति तेषु अन्यतमः अस्माकम् आचार्य हरिकृष्ण महापात्रमहोदय या स्वस्तिपरिवारपक्षतः तेषां चरणारविन्दे पुनः पुनः प्रार्थितते तदाय धन्यवादवाक्यं व्याहरामि। वस्तुतः मन्यः अद्य तु ये अस्माभिः सह संयुक्ताः सन्ति श्रोतारः पश्यन्तु भारतस्य प्रत्येकेषु राष्ट्रेषु ये तु विद्वांसः भवन्ति ते एव अस्माकम् अद्य श्रोतारः आचार्यः सुशान्तराजमहोदयः अस्माभिः संयुक्ताः सन्ति आचार्यः सूर्यमणिरथमहोदयः सन्ति तत्रैव पुनश्च आचार्य राधामाधवदासमहोदयः कुलपतिचरः ये अपि दृश्यन्ति कामाक्षीमहोदयः इदानीं तु दिल्लीतः समागताः सन्ति आचार्य भागीरथी नन्दवर्याः सन्ति
अस्माकं प्रियतमः आचार्य सत्यनारायण आचार्य तिरुपतिया ते अपि सन्ति, ये सर्वे श्रोतारः यत्र तत्र तु सभा कीदृशी महत्वपूर्णा न स्यात्। तत्र बलवलतः एव राजेश अस्माकं राजकुमार महोदयः राधाबल्लभ महोदयः इमे सर्वे अद्य संयुक्ताः सन्ति। अन्याः वयं सर्वे धन्यधन्याः अद्य कार्यक्रमे अस्मान् प्रोत्साहयितुं समागताः सन्ति। अस्माकं पितृकल्पाः आचार्य हरिकृष्ण सत्पथी महोदयः, आचार्य प्रमोद चंद्र मिश्रवर्यः, तेभ्य प्रणति पतिं तदाय धन्यवादं व्याहरामि। आचार्य सोमनाथ दास महोदया अपि राधातत्त्वस्य यद् विश्लेषणम् अस्माकं पुरस्तात् प्रस्तापितं तेन वयं कृतकृत्या नास्त्यत्र सन्देहस्य अवसरः। येषु तेषु स्थलेषु तत्त्वानाम् आवश्यकता वर्तते, गवेषकाणाम् आवश्यकता वर्तते, गवेषणसंस्था भवति व्यासस्य परिवारस्य संस्था। एतदर्थं तत्र येषु तेषु स्थलेषु गवेषणा अपेक्षते तां तं तं स्थलम् इव झटित्येव प्रकाशयितुम् उपस्थापयितुम् इमे आचार्य अस्माकं समर्थः अभवन् सोमनाथदास महोदय। अतः तेषां प्रयासं प्रति व्यासस्य परिवार सर्वदा एव कृतज्ञ। तेभ्य अपि धन्यवादवाक्यं व्याहरामः। अन्ये ये आचार्य अस्माभिः सह संयुक्ताः सन्ति नाम सह तेषाम् अहं तु धन्यवादं न प्रयच्छामि, किन्तु धन्यवादप्रदानस्य आवश्यकता नास्ति। तेषामेव सहयोगेन तेषां कदाचित् आशीर्वादेन व्यासस्य परिवारस्य अयं कार्यक्रमः चलति। आगामिनि भानुवासरतः एव नवीना कल्पना भविष्यति। तत्र ग्रन्थपरिचयः इति एव सिरिच् आगमिष्यति गुरुः ग्रन्थानां, यत्र तु गवेषणा अपेक्षते तादृशानां ग्रन्थानां पाण्डुलिपिनां च परिचालोचनम् अत्र भविष्यति। गवेषकाः सन्ति ये आचार्य मार्गदर्शकाः सन्ति, एकमेकं ग्रन्थमुररीकृत्य तत्र किं वैशिष्ट्यं वर्तते तस्य विषयस्य उपरि वयं तावत् गवेषणां करिष्यामः इति एव कश्चन क्रमः। पुनश्च शतव्याख्यानानां रूपं निश्यति। अतः अस्माकमेव सङ्कल्पाद्य राधायाः तत्त्वं स्वीकृत्य पूर्वस्मिन् भानुवासरे जगन्नाथदेवस्य स्वीकृतिं प्राप्यते। अद्य पुनश्च महाकालमन्दिरं प्रति गच्छामि, तत्रैव भगवन्तं प्रणम्य भगवतः महाकालस्य आशीर्वादं स्वीकृत्य व्यासस्त्री परिवारस्य नवीना तत्र आगामिनि भानुवासरत एव भविष्यति। सर्वेषां कृते धन्यवादः। मन्यः आगामिनि भानुवासरे वयं तावत् गृहत्रयमध्ये ये ग्रन्थाः सन्ति किरातार्जुनीयं शिशुपालवधं पुनश्च नैषधीयचरितं, तत्र प्रथमग्रन्थं पुनरीकृत्य अस्माकं व्याख्यानं भविष्यति। तत्र तु बहु गवेषणा सञ्जाता, पुनश्च तत्रापि किं रहस्यं वर्तते तत् रहस्य पुनरीकृत्य व्याख्यानं भविष्यति किरातार्जुनीयमपि वर्षयति। इदानीं शान्तिपाठस्य कालः समागतः, अहं तु अनुरुन्धि आचार्य उमाकान्तपण्डावर्याः सन्ति ते शान्तिपाठम् उपस्थापयन्ति। मन्ये न सन्ति तर्हि हा शक्तिप्रज्ञा सर् नमो नमः। नमो नमः। अच्छा अच्छा, तर्हि शान्तिमन्त्रम् उपस्थापयन्तु। नमो नमः। आमां ॐ वन्देऽहं मङ्गलात्मानं भास्वन्दं वेदविग्रहं याज्ञवल्क्यमुनिः श्रेष्ठं कृष्णं हरिहरप्रभं जितेन्द्रियं चितक्रोधं सदा ध्यानपरायणम् आनन्दं निलयं वन्दे युगानन्दमुनीश्वरं वेदान्तवेद्यं सकलागमद्यं दयासुधा सिन्धुमनन्तरूपम् श्रीयाज्ञवल्क्यः परिपूर्णचन्द्रं श्रीमद्गुरु नित्यहं नमामि। इन्द्रोपेन्द्रविरं चादीकृटतकृष्णपादुकः नमस्करोमि सत्त्वं तव पादेश्वरोरुहं श्रुतिस्मृतिपुराणानाम् आलयं करुणालयं नमामि भगवत्पादं शङ्करं लोकशङ्करं शङ्करं शङ्कराचार्यं केशवं बादरायणं श्रोत्रभाष्यौ कृतौ वन्दे भगवन्तो पुनः पुनः नारायणं पद्मभवं वशिष्ठं शक्तिं च तत्पुत्रपराशरं च व्यासं सुखं गौडपदं महन्तं भोगीन्द्रयोगीन्द्रमथास्य शिष्यं हरिः ॐ द्यो शान्तिरन्तरिक्षगुंसान्ति पृथिवीस्सान्तिरापस्सान्तिरोषाधायः शान्तिः वानस्पतयः शान्तिस्सान्तिरेवस्सान्तिः सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामया
सर्वे भद्राणि पश्यन्तु मां कश्चित् दुःखभाग भवेत् ओं सहना भवतो सहनौ भुनक्तो सह वीर्यं कर्वावहै तेजस्विनावधितमस्तु मां विद्युषावहै ओं पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय जयतु भारतम् जयतु संस्कृतम् बोल संस्कृत मराठी जय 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 शांति ओम सर्वेभ्यो नमो नमः।